अथा श्रीर्षिस्तुते भृगोर्वशिष्ठः क्रतुरङ्गिराश्च मनोः पुलस्त्यः पुलहश्च गौतमः रेभ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम् सनत्कुमारः सनकः सनन्दनः सनातनोऽप्या सुरिपिङ्गलौच सप्त स्वरः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम् सप्तार्णवः सप्तकुलाचलाश्च सप्तर्षयो द्वे पवनानि सप्त भूरादि कृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम् इत्थं प्रभाते परमं पवित्रम् पठे स्मरेद्वा शृणुयाच्च तद्वत् दुःख प्रणाशत् त्विह सुप्रभाते भवेच्च नित्यं भगवत्प्रसादात् इति श्रीर्षिस्तुतिः समाप्ता।